श्रीमहालक्ष्मीसहस्रनामस्तोत्रमहामन्त्रस्य श्रीमहाविष्णुर्भगवान् ऋषिः, अनुष्टुप् छन्दः, महालक्ष्मीः देवता, श्रीं बीजं, ह्रीं शक्तिः, ह्रैं कीलकं, मम सर्वपीठा परिहारार्थं सर्वदुःखदुरितदारिद्र्यविनाशार्थं सर्वाभीष्टसिद्ध्यर्थं च श्रीमहालक्ष्मीप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम्। पद्मानने पद्मकरे सर्वलोकैकपूजिते सान्निध्यं कुरु मे चित्ते विष्णुवक्षस्थलस्थिते। भगवद्दक्षिणे पार्श्वे श्रियं देवीम् अवस्थिताम् ईश्वरीं सर्वभूतानां जननीं सर्वदेहिनां चारुस्मितां चारुदतिं चारुनेत्राननभ्रुवम् शुकपोलां सुकर्णाग्रन्यस्तमौक्तिककुण्डलाम् सुकेशां चारुबिम्बोष्टिं रक्ततुङ्गघनस्तनीम् अलकाग्रैरलिनिभैः अलङ्कृतमुखाम्बुजाम्।